दशकम् 66 गोपीजनाह्लादनम्। उपयातानां सुदृशां कुसुमायुधबाणपादविवशानाम् अभिवाञ्छिदं विधातुं कृतमतिरभिता जगाधवाममिव। गगनगदं मुनिनिवहं श्रावयितुं जगिथ कुलवधूधर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम्। आकर्ण्यते प्रतीपां वाणीमेणीदृशः परं दीनाः मामा करुणासिन्धो परित्यज्येत्यतिचिरं विलेपुस्ताः। तासां रुदितैर्लपितैः करुणाकुलमानसो मुरारे त्वं तापि समं प्रवृत्तो यमुनापुलिनेषु काममभिरन्तुम्। चन्द्रकरस्यन्दलसत्सुन्दरयमुनातडान्तवीथीषु गोपीजनोत्तरीयैरावादितसंस्तरोऽन्यशीदस्त्वं सुमधुरनर्मालपनैकरसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः स्वमङ्गनालोकमाकुली च गृहे। वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदपि विभो रसविवशस्वान्तानां कान्तसुहृवामदथाः। कन्दलितकर्मलेशं कुन्दमृदुस्मेरवक्त्रपाथोजं नन्दसुत त्वां त्रिजगत्सुन्दरमुपगुह्य नन्दिता बालाः। विरहे शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमयस्तत्र पुनः सङ्गमेऽपि चित्रमिदं। राधा तुङ्गपयोधर साधु परीरम्भलोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान्। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।